ओम मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति जणैर्मुन्नीर्महर्षिभिर्हरतिमन्तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य स्वरप्रकरणे समासस्वरप्रकरणम् इति पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र सर्वादौ अस्माभिः विगतपाठे आरब्धस्य पदे पदेशे इत्येतस्य उदाहरणं दृष्टं मूत्रपदेन प्रस्थितः इति। उदाहरणान्तरञ्च दृष्टम् उच्चारपदेन। तत्र उक्तं मूत्रशब्दः घयन्तः, उच्चारशब्दः घयन्तः थाथ आदिस्वरेण अन्तोदात्तः। थाथ घञ्ताजवित्रकाणाम् इत्यनेन। ततः तत्र अपदेशे किं विष्णुपदम् इति दलकृत्यं विचारितं। ततः निवाते वातत्राणे इति सूत्रं पठितं, तस्य अर्थः दृष्टः। निवात शब्दे परे वातत्राणवाचिनि तत्पुरुषे पूर्वपदं प्रकृत्या इति। ततः कुटीनिवातं कुड्यनिवातम् इति उदाहरणद्वये स्वरव्यवस्था दृष्टा। ततः कुटीशब्दः गौरादिङीषन्तः इत्युक्तं। ततः कुड्यशब्दो ञन्तः यङन्तः इत्यन्ये इति च तत्र दृष्टम्। ततः अग्रे उक्तं वातत्राणे किं राजनिवाते वसति, राजनिवातशब्दोऽयं रूढः पार्श्वे इति तत्र दृष्टं। ततः नाम प्रत्युदाहरणम् अपि अत्र दृष्टं। ततः सूत्रं पठितं शारदेनार्तवे। तत्र ऋतौ भवम् आर्तवं तदन्यवाचि शारदशब्दे परे तत्पुरुषे पूर्वपदं प्रकृतिस्वरं स्यात् इति अर्थः दृष्टः। ततः उदाहरणं दृष्टं रज्जुशारदमुदकं। शारदशब्दो नूतनार्थः, तस्यास्वपदविग्रहः रज्जोः सद्यः उद्धृतं। रज्जुशब्दः सृजेरसुं च इत्याद्युदात्तो व्युत्पादितः अनार्तवे किम् उत्तमशारदम् इति पठितं। ततः सूत्रं पठितम् अध्वर्युक्कषाययोर्जातौ। एतयोः परयोः जातिवाचिनि तत्पुरुषे पूर्वपदं प्रकृतिस्वरं भवति अथवा पूर्वपदं प्रकृतिस्वरं स्यात्। ततः उदाहरणं दृष्टं कठाध्वर्युः दौवारिककषायम् एतद् उदाहरणद्वयं पठितं। ततः उक्तं कठशब्दः पचाद्यजन्तः तस्मात् वैशम्पायनान्तेवासिभ्यश्च इति णिनेः कठचरकाल्लुकिति लुकु। ततः द्वारिनियुक्त इति ठक्यन्तोदात्तो दौवारिकशब्दः इति दौवारिकशब्दविषये अपि उक्तं। तत्र कितः इति स्वरः प्राप्तः भवति, कितः इत्यनेन अन्तोदात्तता भवति इति भावः। ततः जातौ किं परमाध्वर्युः, अत्र जातिवाचकत्वं नास्ति। तदनन्तरं सूत्रं पठितं सदृशप्रतिरूपयोः सादृश्ये इति। एवं खलु, तत्र प्रतिरूपयोः परतः सदृश अपि च प्रतिरूप इति शब्दद्वये परतः सादृश्ये गम्यमाने अनयोः पूर्वं प्रकृत्या प्रकृतिभावः भवति। तत्र उक्तम् अनयोः नाम सदृशप्रतिरूपयोः इति। पितृसदृशः इति पितृप्रतिरूपः इति च उदाहरणं साधितं। ततः उक्तं सादृश्ये किं परमसदृशः समासार्थोत्तर पूज्यमानता न सादृश्यं। तदनन्तरं द्विगौ प्रमाणे इति अग्रिमं सूत्रं पठितं। द्विगौ उत्तरपदे प्रमाणवाचिनि तत्पुरुषे पूर्वपदं प्रकृतिस्वरं प्राच्य सप्तसमाः प्रमाणमस्य
इति प्राच्यसप्तसम इति शब्दविषये मूले एव सूक्ष्मतया उक्तं। प्रमाणे लोदुगोर्नित्यं नाम प्रमाणार्थकस्य मात्रचः लोपव्यवस्था पूर्वं या पठिता सा अपि अत्र स्मारिता इति मात्रचो लुकु प्राच्यशब्दः आद्युदात्तः प्राच्यश्चासौ सप्तसमश्च प्राच्यसप्तसमः इति तत्र उदाहरणं दृष्टं। प्रकृतिस्वरव्यवस्था दृष्टा नाम पूर्वपदप्रकृतिस्वरः अत्र दृष्टः समासस्य इति अन्तोदात्तता प्राप्ता, परन्तु तन्न भवति। कुतः? तत्र द्विगौ प्रमाणे इति वचनात्। इदं सूत्रस्य अर्थः उदाहरणं च चर्चितम्। इदानीम् अग्रे अस्माभिः अस्य दलकृत्यविचारः नाम तत्र पदनिवेशः कुतः कृतः, द्विगौ इति किमर्थमुक्तं, प्रमाणे इति किमर्थम् उक्तम् इति पठिष्यते। ततः पूर्वं तत्र गतपाठस्य अन्ते व्याख्यापङ्क्तयः याः आसन् ताः पश्यामः। तत्र उक्तवान् ततः तत्र नाम अत्र सदृशप्रतिरूपयोः सादृश्ये इत्यत्र पितृसदृशः इत्यादिषु तत्र सदृशग्रहणं कुतः इति एतं विषयमादायापि अस्माभिः चिन्तनं कृतं। तत्र उक्तं प्राच्यशब्दः आद्युदात्तः। तं विचारम् एकवारम् अस्तु समग्रमेव पठामः। पितृमातृशब्दौ उणातिर्जन्तौ चित्स्वरेण अन्तोदात्तौ नन्वत्र पूर्वसदृशसमानार्थ इति तृतीया समासे कृते तत्पुरुषे तुल्यार्थ इत्येव सिद्धं। न च तुल्यार्थयोगे षष्ठ्या अपि विहितत्वेन षष्ठी समासार्थमिदम् इति वाच्यं। तत्र अनभिधानात् षष्ठीसमासो नेत्यपि सुवचत्वादिति चेन्मैवम् अलुक् समासानुरोधेन षष्ठीसमासस्वीकारस्य आवश्यकत्वात्। तद्यथा दास्याः सदृशो वृषल्याः सदृशः इति षष्ठ्या आक्रोशे इत्यलुकु दासिशब्दो दंसेष्टो न आच इति दंसेष्टप्रत्ययः नकारस्य चाकारः प्रत्ययस्वरेण दासशब्दः अन्त उदात्तः टित्वान्ङि यस्य इति लोपः अनुदात्तस्य च यत्र इति ङेप उदात्तत्वं वृषलशब्दात् जातिलक्षणो ङीष् उभयत्रापि उदात्तयणो हल्पूर्वात् इति विभक्तिरुदात्ता। नन्वेवं तृतीया समासादिविधायके पूर्वसदृशसूत्रे सदृशग्रहणं मास्तु सर्वत्र षष्ठीसमासोऽस्ति चेन्मैवं यत्र षष्ठ्यर्थो नास्ति तदर्थं सदृशग्रहणं। विद्यया सदृशः विद्यासदृशः इति अन्यो देवदत्तादिः अत्र प्रतियोगी। प्राच्यशब्द उदात्तः इति द्विप्राग्वागुदप्रतीचो इति यदन्तत्वात् यतो नावः इत्याद्युदात्तः इति एतावत् पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे स्वरप्रकरणे समासप्रकरणस्य तृतीयः पाठः सम्पन्नः अभूत्। अधुना तावत् समासस्वरप्रकरणस्य चतुर्थः पाठः अस्माकं क्रमे आरब्धः भवति। सम्यक्। तत्र अग्रे उच्यते तदेव द्विगौ प्रमाणे इत्यत्र दलकृत्यविचारः एव क्रियमाणः वर्तते। परमसप्तसमम् इत्यस्ति। तत्र सप्तानां समाहारः सप्तसमं। समाहारद्विगुः पात्रादित्वात् स्त्रीत्वाभावः। एवं खलु अकारान्तोत्तरपदो द्विगुः स्त्रियामिष्टः इति खलु उच्यते इति किल पूर्वम् अस्माभिः पठितं। परन्तु पात्राद्यन्तान्न इति कृत्वा यथा पञ्चपात्रम् इत्यादिकं भवति तद्वत् प्रकृते सप्तसमम् इति भवति इति भावः। परमञ्चैतत् सप्तसमञ्च। सम्यक्। प्रकृते
कर्मधारयः वर्तते एतेन प्रमाणार्थः न गम्यते, न च अत्र प्रमाणवाचकः कश्चन मात्रचितिप्रत्ययः तस्य लुग् वा इत्यादिकं वर्तते। सम्यक्। अतः प्रकृते तत्र प्रमाणार्थत्वं नास्ति इति कृत्वा, यद्यपि परतः द्विगु नाम उत्तरपदं प्रकृते द्विगुत्वं भजते, द्विगौ उत्तरपदे इत्युक्तं खलु, द्विगुत्वं भजते, परन्तु तथापि प्रकृते प्रमाणार्थः नास्ति इति कृत्वा अत्र नाम पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इत्येव प्रवर्तते। ततः प्राक्तनं प्रत्युदाहरणम् अहं त्यक्तवान्, तदपि वदामि। द्विगौ किं व्रीहिप्रस्थः इति अस्ति, तत्र व्याख्यात्रा नोक्तम्। अतः व्रीहिप्रस्थ अत्र वयं दृष्ट्वा एव ज्ञातुं शक्नुमः। नाम परतः प्रस्थ इति यः शब्दः वर्तते सः शब्दः द्विगुत्वं न भजते, संख्या पूर्वो द्विगुः इति खलु उच्यते। तस्य द्विगुत्वं नास्ति इति कृत्वा पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य अन्त्यनेन समासान्तोदात्तता एव भवति, ततः शेषनिघातादिकं भवति इति। सम्यक्। इति वर्तते अस्मिन् सूत्रे अत्र कश्चन विशेषः। इदानीम् अग्रिमं सूत्रं पठामः। तत्र व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, गन्तव्यपण्यं। मूले सूत्रं पश्यामश्चेत् गन्तव्यपण्यं वाणिजे इति भवति सूत्रम्। तत्र गन्तव्यपण्यम् इति प्रथमाविभक्तेः एकवचनान्तं भवति, वाणिजे इति सप्तमीविभक्तेः एकवचनं भवति। तत्पुरुषस्यैव प्रसङ्गः अस्ति, यतः तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमाना द्वितीया कृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। बहुव्रीहौ पूर्वपदं, बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सम्यक्। ततः सूत्रार्थः द्रष्टव्यः। व्याख्याता कथयति आदौ, वणिगेव वाणिजः प्रज्ञादित्वादण्। नाम वाणिजः इत्यनेन कश्चन विशिष्टः अर्थः, पृथगर्थः इति न। तत्र तत्र सूत्रार्थः नाम ततः पूर्वम् एतदुक्तं खलु, व्याख्यात्रा उक्तं खलु, वणिगेव वाणिजः प्रज्ञादित्वात् अण्, नाम वणिगेव प्रकृते वाणिजः भवति इति, अर्थे भेदो नास्ति इति। ततः सूत्रार्थः द्रष्टव्यः। वाणिज्यशब्दे परे तत्पुरुषे गन्तव्यवाचि पण्यवाचि च पूर्वपदं प्रकृतिस्वरं। नाम वाणिज इति शब्दः यदा परतः भवति, तत्पुरुषसमासश्च यदि भवति तत्र, तदा पूर्वपदं यदि गन्तव्यवाचि पण्यवाचि च भवति, तदा पूर्वपदप्रकृतिस्वरः भवति, समासस्य इति अन्तोदात्तता न भवति इति भावः। सम्यक्। ततः उदाहरणमत्र साधनीयं। तत्र मद्रवाणिजः इत्यस्ति। मद्रवाणिजः मद्रेषु गत्वा व्यवहरति इत्यर्थः। तर्हि पूर्वपदं प्रकृते तदेव पण्यवाची अस्ति। तत्र पण्यत्वं कथं भवति नाम, तत्र वस्तुतः मद्रशब्दः देशवाचकः वर्तते, गन्तव्यस्थलविशेषः सः भवति। पदार्थानां विक्रयणाय विषयत्वेन ये भवन्ति ते पण्यपदवाच्याः भवन्ति। एवं खलु। अतः प्रकृते मद्रशब्दः पूर्वपदत्वेन यः वर्तते सः पण्यवाचकः वर्तते। कथयति तत्र व्यवस्थां कथयति, मूले पश्यन्तु।
गोवाणिजः इति उक्त्वा सप्तमीसमासः इति च उक्त्वा अग्रे कथयति मद्रशब्दो रक् प्रत्ययान्तः। औणादिकः रक् प्रत्ययः भवति मदधातोः मद्रा इति जायते। अतः कितः इत्यनेन सूत्रेण अन्तोदात्तता भवति। तदग्रे कथयिष्यति। उदाहरणद्वयमपि आदाय चर्चां कुर्वन्नस्ति व्याख्याता अपि। अस्तु, क्रमशः गच्छामः। तर्हि गोवाणिजः इत्यपि पश्यामः। तर्हि मद्रेषु वाणिजः इति विग्रहः कर्तव्यः, गोषु वाणिजः इति च विग्रहः कर्तव्यः। सप्तमीसमासः इति उक्तः वर्तते मूले। व्याख्याता किं कथयति? गोवाणिज गमेर्डोः अन्तोदात्तोऽयं। सम्यक्। डो प्रत्ययान्तम् इदं वर्तते, अतः प्रातिपदिकस्वरत्वात् इदम् अन्तोदात्ततां भजते। पिशोऽन्तोदात्तः अथवा डो इति प्रत्ययः चेत् प्रत्ययः आद्युदात्तश्च तस्य उदात्तता भवति। ततः प्रकृते प्रातिपदिकस्य तु अन्तोदात्तता सिद्ध्यत्येव इति भावः। समीचीनं। सप्तमी समासः इति मूले उक्तं खलु, उभयत्रापि प्रकृते सप्तमी समासः वर्तते। सप्तमी इति योगविभागात् मद्रवाणिज इत्यत्र षष्ठी समासः। किं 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 सप्तमी इति योगविभागात् क्व? तर्हि योगविभागात् एतदनन्तरं पूर्णविरामः स्थापनीयः एवं खलु, अथवा अर्धविरामः स्थापनीयः। तर्हि यदि व्याख्यातुः अनुसारं गोवाणिजः इत्यत्र एव सप्तमी समासः, तर्हि मद्रवाणिजः इत्यत्र तु कथयन्नस्ति एव खलु। मद्रवाणिज इत्यत्र षष्ठी समासः, नाम मद्राणां वाणिजः इति। मद्रेषु वाणिजः इति तथा विवक्षया तादृशोऽपि समासः शक्यः खलु। रक् प्रत्ययान्त इति कथयति। स्फायि तञ्चि इति विहितः रक् तदन्तादित्यर्थः। प्रत्ययस्वरेण अन्तोदात्तोऽयं कः? तत्र मद्र इति शब्दः। तर्हि मद्रवाणिज इति शब्दे समासस्य इति अन्तोदात्तता प्राप्ता, परन्तु तत्र आद्युदात्तत्वमेव एवम् आद्युदात्तत्वमेव भवति। नैव, मद्र इत्यत्र स्वरद्वारा, स्वरस्य प्रकृतिभावद्वारा द्र इत्यत्र विद्यमानः यः अकारः सः अकारः तथैव तिष्ठति। ततः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः अपि च स्वरितात् संहितायाम् अनुदात्तानाम् इत्येते विषयाः प्रवर्तन्ते। गोशब्देपि तथैव गकारात् परतः यः ओकारः तस्य सः उदात्तः तथैव भवति। ततः शेषने घातः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः इत्यनेन वकारात् परतः विद्यमानः यः आकारः तस्य स्वरितविधानं भवति। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः च अवशिष्टानाम् उदात्तानां भवति इति च अत्र स्मर्तव्यम्। सम्यक्। इति उदाहरणे चर्चा। प्रत्युदाहरणम् उच्यते मूले, पश्यन्तु। गन्तव्येति किं परमवाणिजः। तर्हि प्रकृतिपण्यवाचकशब्दः शब्दे पूर्वे सति, नाम पूर्वपदत्वेन सति मद्रवाजिनः इति उदाहरणं साधितम्, अपि च नैव, मया एव तत्र सम्यक् न कृतं वा इति। गन्तव्यपण्यं वाणिजे, आमां तत्र परिष्कुर्वन्तु। मद्रशब्दः पण्यवाचकः नास्ति, परन्तु प्रकृते गन्तव्यवाचकः वर्तते, यतः तत्र गम्यते खलु। गोशब्दः पण्यवाचकः भवति, यतः क्रयविक्रयव्यवहारः पूर्वं गवां माध्यमेन भवति स्म खलु, यतः गौः इति धनम् उच्यते स्म, अधुनापि भवति। अतः मिथः एवं रीत्या तत्र मया मद्रशब्दे यद् प्रमादात् पण्यवाचकत्वम् उक्तं तत् कृपया परिष्कृत्य गृह्णन्तु, तद् गन्तव्यवाचकत्वमेव भजते। अस्तु, तद् प्रत्युदाहरणं यदा विचारितं तदा बुद्धेः उन्मीलनं मम जातं। भवतु, कथयति गन्तव्येति किं परमवाणिजः। सम्यक्। तर्हि तत्र परम इति शब्दः यः अस्ति सः न तु गन्तव्यवाचकः अस्ति, न च वस्तुतः पण्यवाचकः एव अस्ति। अतः प्रकृते पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इति अन्तोदात्तता एव भवति इति भावः। इत्यस्ति कश्चन विशेषः।
इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना वयं पश्यामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति, कथयति मात्रो। मूले पश्यामश्चेत् सूत्रं भवति एवं। मात्रोपज्ञोपक्रमच्छाये नपुंसके। पुनः पठामि, मात्रोपज्ञोपक्रमच्छाये नपुंसके। तत्र मात्रोपज्ञोपक्रमच्छाये इति सप्तमी विभक्तेः एकवचनान्तं पदं भवति। ततः नपुंसके इत्यपि सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र विग्रहः ज्ञेयः। मात्रञ्च उपज्ञा च उपक्रमश्च छाया च। मात्रोपज्ञोपक्रमच्छायं तस्मिन् मात्रोपज्ञोपक्रमच्छाये प्रकृतेपि तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमानाव्ययद्वितीया कृत्याः इत्येतस्मात् सूत्रात् तत्पुरुषे इत्यनुवर्तते। सम्यक्। ततः बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदमित्यनयोः द्वयोः पदयोः अनुवर्तनं भवति। तत्र सूत्रस्य अर्थः द्रष्टव्यः। मूले कथयति, मात्रादिषु परतः, नाम एतेषु कश्चन शब्दः परतः अपेक्षितः, नपुंसकवाचिनि तत्पुरुषे तथा। नाम उत्तरपदत्वेन मात्रादयः अपेक्षिताः वर्तन्ते। तत्पुरुषसमासः यः सम्पन्नः भवति सः समासः नपुंसकवाचकतां भजेत, नपुंसकवाची भवेत्, नपुंसकवाची भवेत्। सम्यक्। तदा पूर्वपदप्रकृतिस्वरः भवति इति भावः। तथेति इत्यस्य अर्थं कथयति व्याख्याता, पूर्वपदं प्रकृतिस्वरं स्यादित्यर्थः। सम्यक्। अग्रे कथयति, नाम उदाहरणं प्रस्तूयते। मूले उच्यते किं, भिक्षायास्तुल्यप्रमाणं भिक्षामात्रम्। एवं खलु। भिक्षायाः इति अस्मिन् विषये व्याख्याता अपि कथयन् अस्ति। पश्यामः। उदाहरणं किं साधनीयं, भिक्षायास्तुल्यप्रमाणं भिक्षामात्रम् इति साधनीयं वर्तते। अस्तु, तर्हि तत्र उच्यते भिक्षाशब्दः अप्रत्ययान्तः उदात्तः। अप्रत्ययान्तः प्रायः अङ् इत्यस्य अ इति स्वीकृतः स्यात् इति चिन्तयामि। मातृशब्दस्तु तुल्यपर्यायः वृत्तिविषये तुल्यप्रमाणे वर्तते। भिक्षायास्तुल्यप्रमाणम् इति अश्वपदविग्रहः षष्ठी तत्पुरुषः। भिक्षायाः तुल्यप्रमाणम् इति अश्वपदविग्रहः भवति। तत्पुरुषेपि तादृशी व्यवस्था अस्ति, अश्वपदविग्रहव्यवस्था। भिक्षामात्रं, तर्हि भिक्षामात्र इत्यनयोः अत्र समासः भवति। भिक्षाशब्दः अन्तोदात्तः इत्युक्तः एव खलु। अतः समासस्य इति तत्र नाम अन्तोदात्तता प्राप्ता, परन्तु प्रकृतसूत्रेण तस्याः निषेधं कृत्वा पूर्वपदप्रकृतिस्वरः भवति। केन, मात्रोपज्ञोपक्रमच्छाये नपुंसके इत्यनेन पूर्वपदप्रकृतिस्वरः भवति। पूर्वपदप्रकृतिस्वरद्वारा च प्रकृते भिक्षा इत्यत्र यः आकारः तस्य उदात्तता भवति, शेषनिघातः भवति। उदात्तादनुदात्तस्य स्वरितः इति प्रवर्तते। स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः च तत्र जायते। सम्यक् इत्यस्ति। तदेव व्याख्यात्रा यदुक्तं, व्याख्यात्रा मूलस्य विषयः उक्तः खलु, नाम अप्रत्ययान्तः। तद् मूले उच्यमानम् अस्ति खलु स्पष्टतया। किं, भिक्षाशब्दो गुरोश्च हलः इत्यप्रत्ययान्तः, नाम भिक्ष इत्येतस्मात् अ इति प्रत्ययः भवति। ततः अजाद्यतष्टाप् इत्यनेन टापि सति भिक्षा इति शब्दः सिद्धः भवति इति भावः। सम्यक्। तदाह किमाह, भिक्षायाः इति पाणिन्युपज्ञमिति। पाणिन्युपज्ञं
इति तु अग्रे अस्ति खलु पाणिन्युपज्ञम्। उपज्ञशब्दे परतः इदम् उदाहरणम्। अतः तत्र पुस्तके भिक्षायाः इति यद् व्याख्यायाम् उक्तमस्ति खलु ततः अनन्तरं पूर्णविरामः स्थापनीयः। पाणिन्युपज्ञमिति उदाहरणान्तरारम्भः जातः अस्ति अधुना। सम्यक्। उपज्ञायते इति उपज्ञा आतश्चोपसर्गे इति कर्मण्यङ् नाम उपसर्गपूर्वकात् ज्ञाधातोः कर्मणि अङ् प्रत्ययः भवति। अङ् तत्त्वाट्टापि सति उपज्ञा इति सिद्ध्यति। आतो लोपीटि च इति यथा यथम् अवगन्तव्यं पूर्वं सर्वं पठितम् अस्ति एव अस्माभिः। सम्यक्। अग्रे पाणिनिशब्दः इयन्तत्वादाद्युदात्तः नाम इञ् इदन्तः वर्तते खलु अतः इनित्यादिर्नित्यमित्यनेन आद्युदात्तः भवति पाणिनिशब्दः। सम्यक्। ततः अपि च पश्यन्तु तर्हि भवन्तः कथं तत्र तद्धितप्रकरणेषु कश्चन इञ् पठितः कश्चन इञ् पठितः तर्हि तत्र अनुबन्धस्य कियत् प्रयोजनं वर्तते। वस्तुतः लोके वा वेदे वा यः कोऽपि शब्दः स्वररहितः नास्त्येव। नाम उदात्तानुदात्तस्वरित स्वरितेति त्रैस्वर्यराहित्यं न भवति लोके वा वेदे वा। आम् तस्य नाम उच्चारणं यद्यपि भवति यथा यथम् उच्चारणमपि भवति उच्चारणभेदः भवितुमर्हति परन्तु अत्र उदात्तः अस्माभिः उच्चारितः इति अनुदात्तः उच्चारितः इति स्वरितः अस्ति अथवा प्रचयः वर्तते एकश्रुतिः वर्तते इति शास्त्रवेत्ता सम्यक्तया ज्ञातुं शक्नोति। सम्यक् भवतु। आम् किं कथयति पाणिनिशब्दः इयन्तत्वात् आद्युदात्तः तस्य उपज्ञा इति षष्ठीसमासः नाम पाणिनेः उपज्ञा इति षष्ठीसमासः भवति। अग्रे कथयति उपज्ञोपक्रमं तदाद्या चिख्यासा इति नपुंसकता कस्य पाणिन्युपज्ञम् इत्येतस्य तच्च अस्माभिः पूर्वं पठितमस्ति। नाम एतेन सूत्रेण नपुंसकलिङ्गता भवति इति भावः। पाणिनि उपज्ञ आद्युदात्तता पकारात् परतः विद्यमानः आकारः उदात्तः भवति। अन्ये सर्वेपि अनुदात्ताः भवन्ति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन णि इत्यत्र विद्यमानः इकारः स्वरितः भवति। ततः स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन प्रचयः भवति नाम एकश्रुतिः जायते इति भावः। सम्यक्। इति उपज्ञशब्दपरतः इदम् उदाहरणं वर्तते। इदानीं क्रमशब्दः अपि अस्ति खलु ततश्च उपक्रम इति शब्दः अस्ति अधुना ततश्च छाया इति शब्दः अपि अस्ति। अतः पश्यामः किम् अग्रे किं व्याख्याता किं कथयति नन्दोपक्रमम् इति षष्ठीसमासः मूले। नन्दोपक्रमं नाम नन्दस्य उपक्रमं नन्दोपक्रमम् एवं खलु कथयति। अत्रापि पूर्वं नपुंसकता केन उपज्ञोपक्रमं तदाद्या चिख्यासायाम् इत्यनेन नपुंसकता भवति इति भावः। नन्दस्य उपक्रमः इति विगृहीतं चेदपि नपुंसकलिङ्गता एतेन सूत्रेणैव भवति। उपक्रम्यते इति कर्मणि घञ् नोदात्तोपदेशस्य इति वृद्धिप्रतिषेधः क्व क्रम इत्यत्र अन्यथा क्राम इति भवति स्म इति भावः। घञ् अस्ति चेत् ञदन्तता भवति कस्य उपक्रम इत्येतस्य परन्तु प्रकृते पूर्वपदं किम् अस्ति पूर्वपदमस्ति नन्द इत्यस्ति एवं खलु। नन्दशब्दः पचाद्यजन्तः यस् मूले उक्तं खलु अजन्तत्वात् चिदन्तत्वम् अस्य भवति चिदन्तत्वात् चितः इति अन्तोदात्तस्वरः प्रकृते प्रवर्तते। अतः तत्र समासस्य इति अन्तोदात्तत्वे प्राप्ते शेषनिघातः पूर्वपदप्रकृतिस्वरः भवति तदनन्तरं शेषनिघातः तदनन्तरं प्रचयः नाम एकश्रुतिः नाम तद् उदात्तादनुदात्तस्य स्वरितः ततश्च स्वरितात् संहितायाम् अनुदात्तानाम् इति इत्यर्थः। समीचीनम्। इषुच्छायम् इषूणां छाया इति तत्पुरुषः छायाबाहुल्यते नपुंसकता तेन नपुंसकता प्रकृते भवति। अन्यथा इषुच्छाया इत्येव स्यात् इति भावः। मूले उच्यते इषुशब्दः आद्युदात्तः नित्वात् अस्तु व्याख्याता किं कथयति इषः किच्च इत्युप्रत्ययान्तः इषुः तत्र निदधिकारात् आद्युदात्तः तदाह इषुशब्दः इति एवं खलु।
अतः इषु शब्दः प्रकृते आद्युदात्तः भवति। अतः इषुच्छाया इत्यत्र इकारः उदात्तः, अन्ये सर्वेपि अनुदात्ताः, उदात्तादनुदात्तस्य स्वरितः इत्यत्र षकारात् परतः उकारः स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन प्रचयः एकश्रुतिः। सम्यक्। अग्रे किमुच्यते? दलकृत्यमुच्यते। किं नपुंसके किं कुड्यच्छाया प्रकृते नपुंसक तत्र यथा इषूणां छाया इषुच्छाया तत्र छायाबाहुल्ये इत्यनेन नपुंसकलिङ्गता कृता खलु। प्रकृते कुड्यस्य छाया कुड्यछाया इत्यत्र बहुलग्रहणसामर्थ्यात् नपुंसकत्वाभावे तत्र पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्येति अन्तोदात्तता एव भवति। ततः यथा यथं शेषनिघातश्च प्रवर्तते इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं भवति सूत्रं सुखप्रिययोर्हिते इति। सुखप्रिययोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। हिते इति सप्तमी विभक्तेः एकवचनान्तं भवति। सुखञ्च प्रियञ्च सुखप्रियतयोः सुखप्रिययोः। ततः अत्र तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमाना व्ययद्वितीया कृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। किञ्च बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सूत्रस्य अर्थः द्रष्टव्यः। मूले उक्तम् एतयोः परयोः हितवाचिनि तत्पुरुषे तथा। सुखशब्दः प्रियशब्दः च यदा परतः भवति, तत्पुरुषः यदि हितवाचकतां भजते तदा तथा नाम पूर्वपदप्रकृतिस्वरत्वं भवति इति भावः। एवं खलु। गमनप्रियम् इत्यस्ति, इदं साधनीयम्। गमनप्रिय इत्यनयोः तत्पुरुषः भवति। ततः गमनाय प्रियम् एतादृशः विग्रहः कश्चन द्रष्टव्यः अर्थानुरोधेन। नाम अत्र हितवाचकत्वमपि तत्पुरुषस्य गम्यमानं भवेत्। तर्हि गमन इति तु ल्युडन्तः वर्तते। गमधातोः ल्युट् प्रत्ययः क्रियते, स च लित्, अतः लित् इत्यनेन आद्युदात्तता भवति। ककारात् परतः विद्यमानस्य अकारस्य उदात्तः अनुदात्तं पदमेकवचनमिति शेषनिघातः। मकारात् परतः विद्यमानः यः अकारः सः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितः। स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन तत्र एकश्रुतिः च ज्ञेयः। गमनसुखम् इत्यस्ति। गमनाय सुखम् एवं खलु। व्याख्याता कथयति समानाधिकरणसमासः म्यूरव्यंसकादिर्वा। एतत् समानाधिकरणं चेत् तर्हि तु गमनं चैतत् सुखञ्च गमनं चैतत् प्रियञ्च इति वा वक्तव्यम्। अथवा मयूरव्यंसकादिर्वा, मयूरव्यंसकादित्वात् वा प्रकृते समासः वक्तव्यः इति भावः। सम्यक् इति। तदनन्तरं तदेव तत्र मूले अपि कथयन्नस्ति खलु। गमनशब्दे लित्स्वरः व्याख्याता च कथयति किं लित्स्वरः इति। गमनशब्दो ल्युडन्तः लितीति सूत्रेण आद्युदात्तः। सः सर्वोऽपि विचारः कृतः एव। अग्रे कथयति हिते किं परमसुखं नाम अत्र तत्पुरुषसम्पन्नस्य पदस्य अथवा तत्पुरुषस्य हितवाचित्वं नास्ति इति कृत्वा परमञ्च एतत् सुखञ्च इत्यत्र समासस्य इति अन्तोदात्तता एव भवति इति भावः। सम्यक्। ततः अग्रिमं सूत्रं पश्यामः, पठामः। सूत्रमस्ति प्रीतौ च इति। सम्यक्। प्रीतौ इति सप्तमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति।
तत्र सुखप्रिययोर्हिते इत्यतः सुखप्रिययोः इति अनुवर्तते। ततः तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। तत्र मूले उक्तं खलु प्रीतौ गम्यायां प्रागुक्तं। प्राक् किमुक्तं नाम गतसूत्रेण यदुक्तम् अर्थे एव परिवर्तनमस्ति, कार्यं तु तदेव यत् पूर्वमुक्तं, निमित्तानि अपि तान्येव। व्याख्याता कथयति सुखप्रिययोः परयोः तत्पुरुषे पूर्वपदं प्रकृतिस्वरं स्यादित्यर्थः। योगविभागः यथासङ्ख्यनिवृत्त्यर्थः। नाम तर्हि एकमेव सूत्रं कुतः न कृतम् इति चेत् यथासङ्ख्यमनुदेशः समानः इति न प्रवर्तेत तदर्थम्। एवं खलु। तर्हि तत्र उदाहरणं ब्राह्मणसुखं पायसम् इत्यस्ति। बाणवः सुखप्रिययोः सुखशब्दे परतः इदमुदाहरणं। प्रियशब्दे परतः छात्रप्रियो अनध्यायः। अस्तु, एतस्य विषये पश्चात् चर्चां करिष्यामः। अग्रे मूले कथयति ब्राह्मणछात्रशब्दौ प्रत्ययस्वरेण अन्तोदात्तौ इति अस्ति। व्याख्याता अधुना किं कथयति तत् पश्यामः। किं कथयति? ननु सुखप्रिययोः इत्येतावत् पूर्वसूत्रं कृत्वा हिते च इति वक्तव्यम्। सूत्रोपन्यासः वस्तुतः कथमस्ति? सुखप्रिययोर्हिते प्रीतौ च। तर्हि तत्र सुखप्रिययोः इति एकं सूत्रम् उक्त्वा इति पूर्वसूत्रं कृत्वा हिते च इति वक्तव्यं। तत्राद्य सूत्रे सुखप्रिययोः प्रीत्यव्यभिचारादेव प्रीतौ गम्यमानायां भविष्यति इति चेत् सत्यम्। प्रीतिग्रहणं तदतिशयप्रतिपत्त्यर्थम्। प्रीतेः अतिशयस्य निश्चयः भवतु, तदर्थं तत्र गृहीतं वर्तते। अतः सूत्रद्वयस्य उपन्यासः एवं कृतः वर्तते। अस्तु, किमुक्तं? ब्राह्मणच्छात्रशब्दौ प्रत्ययस्वरेण अन्तोदात्तौ। ब्राह्मणोपत्यम् इत्यण नाम ब्रह्मणः अपत्यम् इत्यण नाम तेन अण इति प्रत्ययः भवति। सः प्रत्ययः प्रत्ययस्वरेण अन्तोदात्तौ। प्रत्ययः परश्च आद्युदात्तश्च इति खलु उच्यते। कथयति छात्रशब्दः छत्रादिभ्योऽणः इति णप्रत्ययान्तः। सम्यक्। तर्हि ब्राह्मणस्य सुखं ब्राह्मणेभ्यः सुखम् इत्यपि भवितुमर्हति। सम्यक्। तर्हि अन्तोदात्तता भवति ब्राह्मण इति शब्दस्य इति कृत्वा नैव किमुक्तं? ब्राह्मणछात्रशब्दौ प्रत्ययस्वरेण एवं सत्यम् अन्तोदात्त। तर्हि णकारात् परतः विद्यमानः यः आकारः तस्य उदात्तता भवति। ततः अनुदात्तं पदमेकवर्जम् इत्यनेन अनुदात्ताः अन्ये सर्वे भवन्ति। तत्र उदात्तादनुदात्तस्य स्वरितः इति सकारात् परतः उकारः यः वर्तते तस्य स्वरितविधानं भवति। स्वरितासंहितायाम् अनुदात्तानाम् इत्यनेन प्रचयः भवति, नाम एकश्रुतिः। छात्रप्रियः अनध्यायः। नाम यस्मिन् दिवसे अध्यायः नास्ति, नाम अध्ययनं नास्ति, तादृशः अनध्यायः छात्राणां प्रियः भवति। ओह्, अद्य न पठनीयमस्ति, किमपि नास्ति, सुखेन निद्रां वा शयनं वा निद्रां वा क्रीडां वा कुर्मः इति भवति। छात्रेभ्यः प्रियः इति विग्रहः तत्पुरुषसमासः। ततः समासस्य इत्यनेन अन्तोदात्तता प्राप्ता प्रकृतेऽपि प्रीतौ च इत्यनेन सूत्रेण पूर्वपदप्रकृतिस्वरः एव भवति। छात्र इत्यत्र रेफात् परतः विद्यमानः अकारः उदात्तः भवति, अन्ये अनुदात्ताः भवन्ति। उदात्तादनुदात्तस्य स्वरितः इत्यनेन प्रीत्यत्र विद्यमानः इकारः सः उदात्तः स्वरितः जायते। ततः स्वरितासंहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः च तत्र भवति। सम्यक्। ततः
अग्रे किम् उच्यते? प्रीतौ किं राजसुखं राज्ञां सुखम् अथवा राज्ञः सुखम् इत्यपि भवितुमर्हति। अत्र प्रीतिविवक्षा नास्ति, अथवा प्रकृतसूत्रेण तत्र नाम प्रसङ्गानुरोधेन अथवा विग्रहभेदकारणात्, तत्पुरुषविग्रहभेदकारणात् नाम प्रीत्यर्थः गम्यमानः नास्ति इति कृत्वा पूर्वपदप्रकृतिस्वरः न भवति, अपि तु समासस्य इति अन्तोदात्तता एव भवति इति भावः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना पश्यामः। सूत्रं भवति स्वं स्वामिनि इति। तत्र स्वम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। स्वामिनि इति सप्तमीविभक्तेः एकवचनान्तं भवति स्वामिन् इत्येतस्य शब्दस्य। सम्यक्। तत्पुरुषे तुल्यार्थ तृतीया सप्तम्यपमाना व्येदितीया कृत्याः इत्यस्मात् सूत्रात् तत्पुरुषे इत्यनुवर्तते। बहुव्रीहौ प्रवृत्त्या पूर्वपदमित्यतः प्रवृत्त्या पूर्वपदमिति चानुवर्तते। सूत्रस्य कः अर्थः मूले पश्यन्तु। स्वामिशब्दे परे स्ववाची पूर्वपदं तथा तत्पुरुषः अपेक्षितः, नाम प्रकृते स्वामिशब्दः उत्तरपदत्वेन अपेक्षितः। पूर्वपदं स्वशब्दः च यदि भवति तदा पूर्वपदप्रकृतिस्वरः भवति तत्पुरुषसमासे गम्यमाने। अपि च स्ववाचकं पूर्वपदम् अपेक्षितं, स्वम् इति अपेक्षितम् इति न, एवं खलु। गोस्वामी एवं खलु। तर्हि तत्र गोषु स्वामी इति विग्रहे तत्पुरुषसमासः भवति। समासस्य इत्यनेन अन्तोदात्तता प्राप्ता भवति, परन्तु प्रकृतसूत्रेण पूर्वपदप्रकृतिस्वरः भवति। गोशब्दः यः भवति सः डो प्रत्ययान्तः उदात्तान्तः वर्तते। अतः सः ओकारः तत्र उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जं शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः इति च व्यवस्था तत्र अवगन्तव्या भवति। नाम एकश्रुतिः प्रत्युदाह्रियते। स्वं किं परस्वामी, स्वम् इति कुतः उच्यते? तर्हि अत्र पूर्वपदं यद् वर्तते तत् स्ववाचकत्वं न भजते। परस्वामी इति न परमस्वामी, परमश्चासौ स्वामी च, स्वामी इत्यत्र स्वामिन् इति नकारान्तं पदं भवति इति चापि वयं जानीमः। सम्यक् इत्यस्ति। ततः एतत् सूत्रविषये व्याख्यायां किमपि न उक्तं, भवतु नाम चिन्ता नास्ति। अग्रिमसूत्रं प्रति इङ्गितं करोति। पत्या, मूले पश्यन्तु। पत्या वैश्वर्ये इत्यस्ति सूत्रं। पत्या इति पत्यौ इति प्रथमं पदं सप्तमीविभक्तेः एकवचनान्तं भवति। ऐश्वर्ये इति सप्तमीविभक्तेः एकवचनान्तं भवति। तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमाना व्येदितीया कृत्याः इत्यनेन सूत्रेण तत्पुरुषे इत्यनुवर्तते। बहुव्रीहौ प्रवृत्त्या पूर्वपदमित्यतः प्रवृत्त्या पूर्वपदमिति चानुवर्तते। सूत्रार्थः द्रष्टव्यः। मूलेनोक्तः, व्याख्याता कथयति। ऐश्वर्यार्थे पतिशब्दे परे, पतिशब्दः बहुषु अर्थेषु वर्तते, तत्रैव ऐश्वर्यार्थे अपि वर्तते। पूर्वपदं प्रकृतिस्वरं स्यात् तत्पुरुषे। सम्यक्। पूर्वपदं प्रकृतिस्वरभूतं भवति तत्पुरुषसमासे गम्यमाने। सम्यक्। उदाह्रियते मूले। दमूना गृहपतिर्दमे, एवं खलु। गृहपतिः इत्यस्ति, गृहस्य पतिः गृहपतिः। व्याख्याता कथयति गृहपतिरिति षष्ठीसमासे गेहे कः इति कप्रत्ययान्तः गृहशब्दः प्रत्ययस्वरेण अन्तोदात्तः, अन्तोदात्तता प्रकृते भवति इति भावः। कितः इत्यनेन तत्र यः प्रत्ययः सः कित् वर्तते, अतः किदन्तता अस्य भवति इति भावः। एवं खलु इत्यस्ति विषयः। ततः
तर्हि प्रकृते तदेव समासस्य इति अन्तोदात्तता प्राप्ता भवति, परन्तु अत्र पूर्वपदप्रकृतिस्वरः भवति। सम्यक्। अन्यथा अन्तोदात्तकारणात् शेषनिघातत्वात् ऋवर्णः अनुदात्तः भवति स्म, परन्तु तथा न। अतः तस्य गृह इत्यत्र विद्यमानः यः हकारात् परतः अकारः तस्य उदात्तता तथैव तिष्ठति। शेषनिघातद्वारा गृ इत्यत्र विद्यमानः ऋ इति स्वरः अनुदात्तः भवति, अतः मूले तथा तत्र उक्तं। ऋवर्णस्य उदात्तता नास्ति, हकारात् परतः विद्यमानस्य अकारस्य उदात्तता वर्तते, यतः प्रत्ययस्वरेण अन्तोदात्तः अयम् इति कृत्वा। सम्यक्। ततः अनुदात्तं पदमेकवचनम् इत्यनेन पकारात् परतः विद्यमानः अकारोऽपि तत्र अकारः तत्र स्वरितः जायते, ततः शेषनिघातः। क्षन्तव्य एकश्रुतिः नाम स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन इति भावः। समीचीनम् इत्यस्ति विषयः। ततः अग्रिमं सूत्रं वयम् अधुना पठामः। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। न भू, मूले पश्यामश्चेत् सूत्रं भवति न भूवाक्चिद्दिधिषु इत्यस्ति। सम्यक्। तत्र न इति अव्ययपदं भवति। भूवाक्चिद्दिधिषु इति सप्तमीविभक्तेः बहुवचनान्तं भवति इत्यस्ति। तर्हि तत्र विग्रहः द्रष्टव्यः। भूश्च वाक् च चित् च दिधिषुश्च दिधिषुश्च इत्येव एतेषां समाहारद्वन्द्वः भवति। भूवाक्चिद्दिधिषु ह्रस्वनुसे प्रातिपदिकस्य इत्यनेन तत्र ह्रस्वः भवति। दिधिषु इति वस्तुतः दीर्घान्तता अस्ति तस्य शब्दस्य। निष्पन्नस्य पदस्य तु दिधिषु इति रूपं, दिधिषुः इति स्याद् वा इति द्रष्टव्यम्। अस्तु। पत्यावैश्वर्ये इत्यतः पत्यौ नाम समग्रमपि सूत्रमनुवर्तते। तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमाना वेदितीया कृत्याः इत्यस्मात् सूत्रात् तत्पुरुषे इत्यनुवर्तते। बहुव्रीहौ प्रवृत्त्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सम्यक्। तदेव व्याख्याता कथयति भुवादीनां समाहारद्वन्द्वे नपुंसकत्वं ह्रस्वत्वं नाम दिधिषु षु इति दीर्घः यः अस्ति तस्य ह्रस्वत्वं भवति इति भावः। सम्यक् इति अत्र अस्ति विशेषः। सूत्रार्थः द्रष्टव्यः। मूले पश्यन्तु। पतिशब्दे परे ऐश्वर्यवाचिनि तत्पुरुषे। तर्हि अत्र ऐश्वर्यवाचिनि तत्पुरुषे इति कथयन्नस्ति। गतसूत्रस्य अर्थकरणविषये किं कथितवान् पश्यन्तु। ऐश्वर्यार्थे पतिशब्दे परे पूर्वपदं प्रकृतिस्वरं स्यात् तत्पुरुषे। वस्तुतः तथा न वक्तव्यं खलु। तत्र ऐश्वर्यार्थे तत्पुरुषे पतिशब्दे परे पूर्वपदं प्रकृतिस्वरं स्यात् इति सूत्रार्थः कथनीयः इति अहं चिन्तयामि। अन्यथा अत्र अर्थभेदः खलु उच्यमानः अस्ति। पश्यन्तु। तत्र मूले अर्थभेदः दृश्यते खलु। अन्यथा व्याख्यातुः गतसूत्रे अर्थकरणापेक्षया मूले किमुक्तं पतिशब्दे परे ऐश्वर्यवाचिनि तत्पुरुषे। परन्तु उभयथापि अन्वयः सम्भवति खलु। पतिशब्दे परे ऐश्वर्यवाचिनि नाम ऐश्वर्यवाचिनि पतिशब्दे परे तत्पुरुषे नैतानि प्रकृति इत्यपि वस्तुतः अन्वयः शक्यते खलु। ऐश्वर्यवाचिनि इति पतिशब्दे इत्येतस्यापि अर्थः भवितुम् अर्हति किल। अतः व्याख्यात्रा यदुक्तं पूर्वं किम् ऐश्वर्यार्थे पतिशब्दे परे, तर्हि प्रकृतेपि मूले यद् नाम न भूवाक्चिद्दिधिषु इत्यस्य यः सूत्रार्थः उच्यमानः वर्तते तत्रापि पतिशब्दे इत्यनेन सह एव ऐश्वर्यवाचिनि इत्येतस्य एव तत्र अन्वयः कर्तव्यः वा इति चिन्तनस्य विषयः अस्ति अत्र।
टीकान्तरं पश्यामि चेत् तर्हि तत्र तु समासस्य नाम तत्पुरुषस्य एव ऐश्वर्यवाचिनि तत्पुरुषे इति पदस्य एव ऐश्वर्यवाचिनि इति पदं क्वचित् व्याख्यातं दृश्यमानं वर्तते। भवतु नाम आं तर्हि सूत्रार्थः अवगतः खलु। पतिशब्दे परे ऐश्वर्यवाचिनि तत्पुरुषे नैतानि प्रकृत्याः इमानि प्रकृत्या न भवन्ति इति नाम पूर्वपदप्रकृतिस्वरत्वं न भवति परन्तु समासस्येति अन्तोदात्तता एव भवति इति भावः। व्याख्याता कथयति एतानि इति भूवाक्चिद्दिधिषु एतानि शब्दस्वरूपाणि इति भावः। न प्रकृत्या पूर्वेण प्राप्तः प्रतिषिध्यते केन पत्या वैश्वर्ये इत्यनेन प्राप्तः प्रतिषिध्यते। क्रमशः उदाहरणानि पश्यन्तु। भूपतिरिति भूपतिरित्यादि मूले अस्ति खलु भुवः भूपतिः वाक् पूर्वत्वे वाक्पतिः चित्पूर्वत्वे चित्पतिः ततः दिधिषु पूर्वपदे दिधिषु पति इति सम्यक् व्याख्याता कथयति षष्ठीसमासाः एते तत्र भ्वादयस्त्रयः क्विबन्ताः भू वाक् चित् क्विप् कित् अतः कितः इत्यनेन अन्तोदात्तता स्यात् खलु। यतः क्विप् कित् वर्तते खलु अतः नाम भू इत्यस्य वाक् इत्येतस्य चित् इत्येतस्य च शब्दस्य तत्र कितः इत्यनेन अन्तोदात्त सत्यम् अन्तोदात्तता एव। अग्रे कथयति दिधिषु शब्दः अन्दूद्रम्भूजम्बूक फेलुकर्कन्धूदीधीषु इत्युप्रत्ययान्तः निपातितः सर्वेप्यन्तोदात्ताः नाम सर्वेपि एते अन्तोदात्ताः वर्तन्ते। तर्हि तदेव अन्तोदात्तत्वात् आदौ तु समासस्य इति अन्तोदात्तता प्राप्ता तत्प्रबाध्य पत्या वैश्वर्येत्यनेन पूर्वपदप्रकृतिस्वरत्वं प्राप्तं परन्तु न भूवाक्चिद्दिधिषु इत्यनेन पूर्वपदप्रकृतिस्वरस्य निषेधेन पुनः समासस्य इति अन्तोदात्तत्वप्रतिप्रसवः अतः अन्तोदात्तत्वस्य पुनः अत्र सिद्धिर्जायते इति भावः। समस्तपदस्य अन्तोदात्तत्वम् आहत्य भवति इति भावः। ततः शेषनिघातत्वात् अन्येषां सर्वेषामपि अनुदात्तत्वं भवति इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रमग्रे दृश्यते। वा भुवनम् इति वा इति अव्ययं भवति विकल्पद्योतकं। भुवनम् इति प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक् तत्र प्रकृते तदेव पत्या वैश्वर्ये इत्यतः एतत् समग्रं सूत्रम् अनुवर्तते। अपि च तत्पुरुषे तुल्यार्थतृतीया सप्तमी एवं खलु तत्पुरुषे तुल्यार्थतृतीया सप्तम्यपमानाद् ये द्वितीयाकृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः प्रकृत्या पूर्वपदम् इति च अनुवर्तते। सम्यक् तत्र किं कथयति मूले पश्यन्तु। शेषपूरणेन सूत्रार्थः उच्यते। उक्तविषये व्याख्याता कथयति उक्तविषये इति ऐश्वर्यवाचिनि पतिशब्दे परे पतिशब्देन सह एव अन्वयः तेन कृतः वर्तते। पुनरपि ऐश्वर्यवाचिनि पतिशब्दे परे भुवनशब्दः पूर्वपदप्रकृतिस्वरः स्यात्। पत्या वैश्वर्ये इति प्राप्ते विकल्पोऽयम् अयं विकल्पः अस्ति। तर्हि पूर्वपदप्रकृतिस्वरः यत्र वर्तते तत्र तु भुवन इति च शब्दः भुवनपतिरिति कथयति तद्विषयेपि कथयति। स्वरविवेकः कर्तव्यः खलु तदर्थं प्रत्ययः ग्राह्यः खलु कथयति भुवनपतिरिति। भुवनशब्दः क्युन् प्रत्ययान्तः नित्स्वरेण आद्यदात्तः कथयति खलु मूले भूसूधूभ्रस्जिभ्यः इति क्युन्नन्तः भुवन् शब्दः तेन निदन्तता अत्र आयाता खलु। अतः नित्यादिर्नित्यम् इत्यनेन तत्र
किम् अन्तः भुवनशब्दः नित्स्वरेण आद्युदात्तता तत्र भवति। अतः भकारात् परतः यः विद्यमानः उकारः वर्तते तस्य उदात्तता भवति, शेषनिघातः भवति। वकारोत्तरवर्ती अकारः उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितः भवति। ततः स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः अपि अवगन्तव्या इति अयमस्ति अस्मिन् सूत्रे विशेषः। अग्रिमं सूत्रं पश्यामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। आशङ्काबाध मूले पश्यन्तु। आशङ्काबाधनेदीयस्सु सम्भावने। पुनः पठामि। आशाङ्का इति पाठः दृश्यते, तथा नास्ति, दुष्टः पाठः। तत्र आकारः शा इति नास्ति, श इति अस्ति। आशङ्काबाधनेदीयस्सु सम्भावने इति भवति सूत्रम्। पदच्छेदं प्राप्नुमः आदौ, पदच्छेदं जानीमः आदौ। तत्र आशङ्काबाधने दीयस्सु सप्तमी विभक्तेः बहुवचनान्तम् इदं भवति। आशङ्काबाधने दीयस्सु इति एकमेव पदम्। आशङ्कञ्च आबाधञ्च नेदीयः च। आशङ्काबाधने नेदीयस्सु, नेदीयः च। आशङ्काबाधने नेदीयसः इतरेतरयोगद्वन्द्वः भवति। एवं खलु? नैव। आशङ्काबाधने नेदीयांसि, तेषु आशङ्काबाधने नेदीयस्सु एवं विग्रहः कर्तव्यः। तत्पुरुषे तुल्यार्थतृतीया सप्तम्युपमाना व्ययद्वितीया कृत्याः इत्यतः तत्पुरुषे इत्यनुवर्तते। बहुव्रीयौ प्रवृत्त्या पूर्वपदम् इत्यतः पूर्वपदमिति च अनुवर्तते। सम्यक्। ततः सूत्रार्थः द्रष्टव्यः। सूत्रार्थं प्रति आगच्छन् व्याख्याता ततः पूर्वं कांश्चन विचारान् कथयन्नस्ति। अतः तमपि शृणुमः। किं कथयति? अस्तित्वाध्यवसायः इति आशङ्काबाधित आशङ्का आदौ सूत्रार्थमेव कथयन्नस्ति व्याख्याता। आशङ्काबाधनेदीयस्सु उत्तरपदेषु, नाम उत्तरपदत्वेन एते अपेक्षिताः। सम्यक्। सम्भावनवाचिनि तत्पुरुषे, तत्पुरुषः यः भवति, अत्र समासः यः भवति, तस्य सम्भावनवाचकत्वं स्यात्। पूर्वपदं प्रकृतिस्वरं स्यात्। पूर्वपदस्य प्रकृतिस्वरता प्रकृते भवति इति सूत्रस्य अर्थः। अग्रे कथयति शकिशङ्कायाम् तत्र एषः वस्तुतः सूत्रार्थः उक्तः, मूले सूत्रार्थः न उक्तः, साक्षात् उदाहरणचर्चा क्रियमाणमस्ति। भवतु नाम किं कथयति? शकिशङ्कायां क्व आशङ्क इति पदे आङ् उपसर्गपूर्वकातः बाध्रिविलोडने बाध इत्यत्र आङ् पूर्वाभ्यां कर्मणि घञ्, नाम आबाध आशङ्क इत्यत्र कर्मणि घञ् प्रत्ययः वर्तते। अतः ञित्वात् नित्यादिनित्यनित्यनेन आद्युदात्तता स्याद्वा? अस्तु, पश्यामः अग्रे। अतिशयेन अन्तिकन्नेदीयः, एतद्रूपं पूर्वं साधितं खलु। अन्तिकबाढयोर्नेदसाधौ इति सूत्रं पूर्वं पठितमस्ति। तद्विषये कथयति। अतिशयेन अन्तिकन्नेदीयः, द्वयोः अन्तिकयोर्मध्ये एकस्य अतिशयविवक्षायाम् ईयसुनि अन्तिकबाढयोर्नेदसाधौ इति नेदादेशः पूर्वं पठितमस्ति। तद्धितप्रकरणे सुतरां पठितमस्ति। अस्तु, अग्रे। गमनाशङ्कादयो विशेषणसमासः मयूरव्यंसकादयो वा। सम्यक्। अत्र उदाहरणेषु तत्र विशेषणसमासो वा अथवा मयूरव्यंसकादित्वाद्वा समासस्य निर्वाहः कर्तव्यः इति भावः। अस्तित्वाध्यवसाय इति एतत् उदाहरणचर्चा या अस्ति, तां चर्चां वयम् अग्रिमे पाठे करिष्यामः। अलम् अद्यतनपाठे विचारैः मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदी यं विरच्यते
श्रौत्रारहन्ती च नैर्गुण्यैर्महर्षिभिर्हरिदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम्। एवञ्च समासस्वरप्रकरणस्यास्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।